च मे मयश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे क्षीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भय सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे। ॐ नमो भगवते रुद्राय ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात एष शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया शिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचागशीः यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गंशेः पुरुषं जगत् शिवेन वचसा त्वा गिरिसाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषक् अहेगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः अधो यस्त्वाम्रो अरुण उत बभ्रः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वै असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टा मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोर्ज्यां याश्च देहस्त इषवः पराता भगवो वप अवदत्यधनुस्त्वगुं सहस्राक्षशते शुधे निशीर्यशल्यानां मुखा शिवो नः सुमना भव विद्यन्धनः कपर्दिनो विशल्यो बाणवागुं उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः हेतर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानाथदाय धृष्णवे उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो य इषुधिस्तवारे अस्मिन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो शेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पतीनां पतये बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्य मनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्वयौषधीनां पतये नमो नम उच्चै घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवेत यथावते सत्त्वनां पतये नमः। नमः सहमानायुनिव्याधिनः व्याधिनीनां पतये नमो नमः ककुभ स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचे। परिचरायारण्यानां पतये नमो नमस्कृकादिभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमोऽसि मध्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधाने वो नमो नम आयश्चद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च क्षेत्रेभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो भ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च कवर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय क्षतधन्वने च नमो गिरिशाय च शिपिविष्टाय मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धन् अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्व्याय चावस्वन्याय च नमः स्रोतस्याय च ग्रीव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय न्याय च बुद्धियाय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्य नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुषेणाय च शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च सङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वेषायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्त नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कर नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च रात्याय च नमः षष्ठ्याय च सिगत्याय च प्रवाह्याय च। नम हिरण्याय च प्रभथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च नमः षष्ठ्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्प्याय च शूर्प्याय च नमः पर्ण्याय च पर्णसद्याय च नमोपगुरमाणाय चाभिघ्नते नमाख्यजते च प्रख्यजते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्के नम आनिर्हतेभ्यो नम आमीवत्केभ्यः। द्रापे अन्धसस्पते दरिद्रं नीललोहित येषां पुरुषाणामेषां पशूनां माभेर्मा रोमु येषां किञ्चनामते। शिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे। इमागुं रुद्राय तपसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिं। यथा नश्यमषद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम्। मृडानो रुद्रातु नो मयस्कृधि क्षयद्वीराय नमसा विधेमते। यच्छञ्चयाश्च मनुरायजे पिता तदस्याम तव रुद्रप्रणीतौ। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम्। मानो वधेः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः। तनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः। वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते। आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु। रक्षा च नो अधि च देव ब्रूह्यथा च नः शर्म यच्छद्विबर्हाः। स्तुहि श्रुतं गर्तसदं युवानं मृगन्न भीमुपहतृमुग्रम्। मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः। परिणो रुद्रस्य हेतुर्वृणत्तु परित्वेदस्य दुर्मतिरघायोः। अवस्थिरामघवद्भिस्तनुष्वमेढ्वस्तु तुर्याय मृडय। मीढुष्टमशिवतम शिवो नः सुमना भव। परमे वृक्षायुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रतागहि। विकिरितविलोहित नमस्ते अस्तु भगवः। सहस्रगुहेतयोन्यमस्मन्निवपन्तु ताः। सहस्राणि सहस्रधा बाहुवोस्तव हेतयः। तासामीशानो भगवः पराचीनामुखावृधि। सहस्राणि सहस्रशो ये रुद्राधिभूम्यां। तेषागुं सहस्रयोजने वधन्वानि तन्मसि। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि। नीलग्रीवाश्चिदिगण्ठाः सर्वाधः क्षमाचराः। नीलग्रीवाश्चिदिगण्ठादिवगुं रुद्रा उपश्रिताः। ये वृक्षेषु सस्पञ्जरा नीलग्रीवा विलोहिताः। ये भूतानामधिपतयो विशिखाशः कपर्दिनः। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये पथां पथि रक्षय ऐलवृथा यव्युथा। ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिणः। य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे। तेषागुं सहस्रयोजने वधन्वानि तन्मसि। यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रदीचे दशोदीचे दशोर्ध्वास्तेभ्यो तेयं विष्मायश्च नो द्वेष्टितं भोजं भेदधामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। यो रुद्रो अग्नौ अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। तमष्टुहयस्रुतिस्रुधन्वायो विश्वस्य क्षयति भेषजस्य कामहे मनसाय रुद्रं नमोभिर्देवमसुरं ध्रुवस्य। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः। एते सहस्रमयुतं पाशामृत्यावृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि। प्राणानां ग्रन्थिर्शिरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। शान्ति शान्ति शान्तिः। ॐ अग्ना विष्णु सजोषसेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम्। वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगोषु च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशिश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नुगामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुगं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्ज मे सुहृदा च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शुद्धिश्च मे सुपेदिश्च मे कृषिश्च मे वृष्टिश्च मे दीप्रं च मे औद्भिज्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे क्षुरिश्च मे कूयवाश्च मेऽन्नं च मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे माषा तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुरा प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे वीरुधश्च म ओषधयश्च गिट्टपच्यं च मे ग्राम्याश्च पशवारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे। अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे ओषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगोषश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागोषश्च मेऽन्तर्यामश्च ऐन्द्रवायवश्च मे मैत्रावरुणश्च आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च रुग्राश्च मे दिग्राह्याश्च म ऐन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्वलीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे भौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे हृदयश्च मे शमदाश्च मे ग्रावाणश्च मे स्वरवश्च म धिजवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतवृक्ष म आधवरीय आग्नेध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च पचिताश्च मे वभृतश्च मे स्वगागारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरी रङ्गुलयोदिश यज्ञेन कल्पन्तावृक्च मे साम च मे स्तोमश्च मे यदिश्च मे दीक्षा च मे व्रतं च मे होरात्रयो वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दित्यवाक् चौहे च मे पञ्चाविश्च मे पञ्चावी त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक् च मे तुर्यौही च मे पष्ठवाक् च मे पष्ठौही च म उक्षा च मे रभश्च मे वेहश्च मे नड्वाञ्च मे धेरुश्च म आयुर्यज्ञेन कल्पतां प्राणो अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञो यज्ञेन कल्पताम्। एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयो सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशत् त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रथमश्च बीजश्च क्रतुश्च शुभश्च मूर्धा च व्यश्निश्च यश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहुर्मनुर्यज्ञनेर्बृहस्पतिरुक्थामत् सगोषितद्विश्वे देवा सूक्तवाचः पृथिवीमाधर्मामाहि गुंशेर्मधुमनिष्ये वक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासं श्रोषेण्यां मनुष्येभ्यस्तन्मा देव शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽज्यायागश्च पूरुषः। पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदेत् पुरुषः पादोऽस्येह भवत् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युग्मः शरत्थविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषदाज्यं पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः पुरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च दस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः भ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण। सर्वं मनिषाण। जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः। पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा। ओश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय शंयोः। विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरितादिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यपिता तनूनाम्। प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमा सधस्तात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः। रत्नोषिगमीढ्यो अध्वरेडु सनाच्च होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरेम। नागस्य पृष्ठमभिसंवसानो वैष्णवीं लोकैहमादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्।